नारायणीयं दशकं सिक्स्टि सिक्स् सान्त्रानन्दरागम् उबायदानां सुदृशां कुसुमायुधपानपादविवशानाम् अभिवाञ्चितं विदातुं कृतमधिरपिता जगादवाममिव वाममिव गगनगदं मुनिवहं श्रावयितुं जगितकुलवधूधर्मं धर्म्यं खलु देवचनं कर्मदुनो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रदीपाम् वाणिमेतृषपरन्ती नाः मामा करुणा परित्यजेति अधिचिरम् विले पुस्ताः दासाम् रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वम् ताभिः समम् प्रवृत्तो यमुना पुलिनेषु काममपि चन्द्रकरस्यन्दलसत् सुन्दर यमुनातडाङ्गवीदीषु गोपीजनोत्तरीयैः आपादितसंस्तरो न्यशीदस्त्वम् सुमधुरनर्मलापनैः करशङ्करहनैश्च सुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गनालोकमागुलि वासोहरणदिने यत्वासोहरणं प्रतिश्रुतं दासां तदपि विभो रसविवश स्वान्तानाम् गान्तसुप्रुभामदताः कन्दलिदकर्मलेशम् कुन्दम् ऋतुस्मेर वक्त्रपादोजम् त्रिजगत् सुन्दरमुपकुह्य नन्दिता बालाः फिरहे शृङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वम् निरतरमङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधातुङ्गभयोदर साधुपरीरम्ब आराधये भवन्तम् भवनपुरादीश समयसकलकदान् ಸರ್ವ ಗೋವಿಂದನಾಮಸೀರ್ತನ ಗೋವಿಂದ ಗೋವಿಂದ